हरिः ओम् नमस्सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य त्रयोदशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। समासप्रकरणस्य अध्ययनं प्रचलतस्ति। अद्य अस्मिन् प्रकरणे विद्यमानानाम् अवशिष्टानां लेखानाम् अध्ययनं कृत्वा अस्य प्रकरणस्य अपि अध्ययनं समापयामः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानौ पञ्चसप्तत्याधिकशततमषट्सप्तत्याधिकशततमौ लेखौ एतौ द्वौ अपि लेखौ कुत्सित इति शब्दस्य समासः कथं भवति, तस्मिन् समासे कुत्सित इति शब्दे किं परिवर्तनं भवति इत्यस्मिन् विषये किञ्चित् प्रतिपादयतः। तत्र आदौ द्वितीयाध्यायस्य द्वितीये पादे कुगतिप्रादयः इति सूत्रं विद्यते। अनेन सूत्रेण कुत्सितः इत्यस्मिन् अर्थे कु इति अव्ययेन सह तत्पुरुषसमासः भवितुम् अर्हति। यथा कुत्सितः पुरुषः, कुत्सितः इत्युक्ते पापी इति अर्थः, निन्दनीयः, हेटेड इति भिन्नाः अर्थाः। कुत्सितः पुरुषः कुपुरुषः, कुत्सितः जनः कुजनः, कुमार्गः कुदेशः, कुदृष्टिः कुपुत्रः, कुग्रामः, बहूनि प्रचलितानि उदाहरणानि वक्तुं शक्यन्ते। सर्वत्र विग्रहे कुत्सितः इति शब्दः विद्यते, समासे तु कु इति शब्दः अस्ति। परन्तु बहुषु समासेषु कुत्सित इति पूर्वपदस्य स्थाने कु इति शब्दः यदा विद्यते तदा प्रक्रियायां कु इत्यस्य कुत्रचित् अन्ये केचन आदेशाः अपि भवितुम् अर्हन्ति। अस्मिन् सन्दर्भे अष्टाध्याय्यां षष्ठाध्यायस्य तृतीये पादे 63101 इति सूत्रं पश्यामश्चेत् कोः कत् तत्पुरुषे अचि तत्पुरुषसमासे कु इत्यस्य के आदेशाः भवितुम् अर्हन्ति इत्यस्मिन् विषये कोः कत् तत्पुरुषे अचि इत्यस्मादारभ्य 108 इति सूत्रं यावत् पथि च छन्दसि इति सूत्रं यावत् भिन्नाः नियमाः भिन्नानि सूत्राणि उक्तानि सन्ति। एतेषु सर्वेषु सूत्रेषु किम् उच्यते इति चेत् कु इति यः शब्दः समासे प्रयुज्यते तस्य कस्मिन् स्थले के आदेशाः भवन्ति इति। एतेषां सर्वेषां सूत्राणाम् उदाहरणैः सह अध्ययनम् अपेक्ष्यते। तत्र सूत्राणाम् अर्थः नापेक्षितः, केवलं सूत्रं तस्य आनुपूर्वी तथा च तस्य उदाहरणम् इत्येव अपेक्षितम्। अतः पश्यामः, तत्र आदौ कु इत्यस्मात् अनन्तरं यदि अजादि उत्तरपदं विद्यते, उत्तरपदस्य प्रारम्भे स्वरः अस्ति, तर्हि कोः कत् तत्पुरुषे अचि षष्ठाध्यायस्य तृतीयपादे इदानीमेव मया दर्शितम्। अनेन सूत्रेण कु इत्यस्य कद इति आदेशः भवति। मूलरूपेण तत्र आदौ कु भवेत्, तदनन्तरम् अजादि उत्तरपदमस्ति चेत् तस्य कद इति आदेशः भवति। यथा कुत्सितम् अन्नम्। अतः अत्र कुत्सितम् अन्नम् इति विग्रहः कुत्सितम् इत्यस्य स्थाने आदौ कु इति भवेत्। कु अन्नम्। इदानीम् अग्रे उत्तरपदम् अजादिः अस्ति, अतः को कत् तत्पुरुषे अचि इति सूत्रेण तत्पुरुषसमासस्य विषये कु इत्यस्य कद् इति आदेशः भवति। कद् प्लस् अन्नं कदन्नम् इति तत्र रूपं सिद्ध्यति। कुत्सितम् अन्नं कदन्नम्, कुत्सितः अश्वः कदश्वः, कुत्सितः
आहारः कदाहारः कुत्सितः अंशः टाइपिंग मिस्टेक कदंशः कुत्सिता अम्बा कदम्बा कदुद्देशः कदूर्मिः कदर्थः इति अस्य भिन्नानि उदाहरणानि सन्ति एतत् सूत्रम् अस्य कु इत्यस्य आदेशप्रकरणस्य मुख्यं सूत्रम् अतः कु इत्यस्मादनन्तरं हलादिः उत्तरपदं विद्यते चेत् किमपि परिवर्तनं न भवति कु इत्यस्मादनन्तरम् अजादिः शब्दः उत्तरपदरूपेण विद्यते चेत् कु इत्यस्य कद आदेशः भवति इति अत्र मुख्यः नियमः इतोपि अग्रे केचन विशिष्टाः लघवः नियमाः सन्ति तत्र कु इत्यस्माद् अनन्तरं कानिचन विशिष्टानि हलादि उत्तरपदानि विद्यन्ते चेदपि कु इत्यस्य कद आदेशः भवति अतः पूर्वं किं दृष्टं जनरल रूल हलादि उत्तरपदमस्ति चेत् किमपि न भवति अजादि उत्तरपदमस्ति चेत् कद आदेशः भवति परन्तु इदानीं केचन विशेषनियमाः कु इत्यस्मात् अनन्तरं त्रि इति शब्दः विद्यते चेत् कु इत्यस्य कद आदेशः भवति त्रौ च इति तत्र वार्तिकरूपेण अयं नियमः पाठ्यते कु प्लस् त्रय कद प्लस् त्रय खरिच इति चर्त्वे कत् प्लस् त्रय कत्रय इति रूपं सिद्ध्यति अग्रिमं सूत्रं रथवदयोश्च षष्ठाध्यायस्य तृतीयपादे अस्मात् सूत्रादेव को कत् तत्पुरुषे अचि इत्यस्माद् अनन्तरमेव इदं विद्यते रथवदयोश्च रथः इति शब्दः अस्ति चेत् वदः इत्युक्ते वक्ता इति शब्दः अस्ति चेदपि एतौ द्वौ अपि हलादी शब्दौ तथापि अनेन सूत्रेण कु इत्यस्य कद आदेशः भवति कुत्सितः रथः कद्रथः कुत्सितः वदः वक्ता इत्यस्मिन् अर्थे अयं शब्दः कुत्सितः वदः कद्वदः इति अत्र शब्दौ सिद्ध्यतः अग्रिमं सूत्रं तृणे च जातौ तृण इति शब्दः उत्तरपदरूपेण विद्यते चेत् विशिष्टजातेः निर्देशार्थं कु इत्यस्य स्थाने कद आदेशः भवति तृणशब्दे उत्तरपदे कतृणा इति तत्र शब्दस्य सिद्ध्यर्थं कतृणा इति जातेः कस्याः जातेः नाम it is a type of species or it is a type of grass that we are describing over here so कतृणा नाम जातिः इत्यत्र कुत्सितं तृणम् इत्यस्मिन् अर्थे कुत्सित इत्यस्य स्थाने आदौ कु इति भवति तस्य अग्रे कद इति आदेशः भवति typical unwanted weed that occurs on the grassland we can call it as katruna nama jatihi if it belongs to a certain family otherwise if it's just a random unwanted plant or grass तत्र कुत्सितं तृणं कुतृणम् इति सामान्यरूपेण निर्देशः भवति तत्र आदेशविधानं न भवति विशिष्टस्य पदार्थस्य नो चेत् विशिष्टायाः जातेः निर्देशार्थं कुतृणम् इत्यस्य स्थाने कतृणा इति कदादेशे कृते रूपं सिद्ध्यति इतोपि अग्रे कानिचन सूत्राणि सन्ति कु इत्यस्मात् अनन्तरं यदि पथिन् इति शब्दः आगच्छति नो चेत् अक्ष इति शब्दः आगच्छति तर्हि कापथ्यक्षयोः we are going in the same sequence तत्र रथवदयोश्च तृणे च जातौ अग्रे अस्ति कापथ्यक्षयोः कापथ्यक्षयोः इति सूत्रेण कु इत्यस्य इदानीं का इति आदेशः भवति पूर्वं तु कद इति आदेशः आसीत् इदानीं का इति आदेशः भवति कुत्सितः पन्थाः a road that is not very much liked by people or a road that gives you trouble kutsitaha panthaha this is a spelling mistake kutsitaha panthaha ku pathin ityatra
कु इत्यस्य स्थाने का इति आदेशः भवति। अग्रे प्रक्रिया अपि मया लिखिता अस्ति, भवतां कृते तस्य अध्ययनं नावश्यकम्। पथिन् इत्यत्र नस्तद्धिते इति टिलोपः, तदनन्तरम् अ इति समासान्तप्रत्ययः भवति। कुपथ कापथ, कु प्लस् पथिन् कापथ इति अत्र का इति आदेशे कृते शब्दः सिद्ध्यति। अनेनैव प्रकारेण अस्मिन् सूत्रे उक्तः द्वितीयः शब्दः अक्ष इति, कुत्सितः अक्षः। अक्ष इत्युक्ते इन्द्रियम्, नाट् नेसेसरिली एन् ऐ, इन्द्रियम्। कुत्सितः अक्षः काक्षः इति अत्र तत्पुरुषसमासेन रूपं सिद्ध्यति। अग्रे अपि एकं सूत्रं, कु इत्यस्मात् अनन्तरं यदि पुरुष इति उत्तरपदं विद्यते, कुत्सितः पुरुषः इति अर्थः, तर्हि तत्र तदनन्तरं विद्यमानं सूत्रं विभाषा पुरुषे। विभाषा पुरुषे इति सूत्रेण विकल्पेन कु इत्यस्य का आदेशः भवति। अतः कु इति अस्ति, तस्य स्थाने विकल्पेन का आदेशे कृते कुपुरुषः नो चेत् का पुरुषः इति उभयथा सिद्ध्यति। अतः अत्र कु इत्यस्माद् अनन्तरं पुरुष इति उत्तरपदमस्ति चेत् कुपुरुषः का पुरुषः उभयथा सिद्ध्यति। विभाषा पुरुषे इति अत्र सूत्रम्। अस्मिन्नेव सन्दर्भे भवतां पुस्तके एतद् विशेषरूपेण निर्दिष्टमस्ति, कः पुरुषः। प्रायेण रीजनल लैंग्वेजेस, प्रांतीय भाषासु कः पुरुषः इति शब्दः अस्मिन्नेव अर्थे प्रयुज्यते, परन्तु अयं संस्कृत शब्दः न, अस्य संस्कृते प्रयोगः मा भूत्। कुपुरुषः नो चेत् का पुरुषः इत्येव साधुशब्दयोः प्रयोगः करणीयः। एतत् सर्वं यत्किमपि अस्माभिः इदानीं दृष्टं, को कत् तत्पुरुषे अचि रथवदयोश्च तृणे च जातौ कापथ्यक्षयोः तथा च विभाषा पुरुषे, एतत् सर्वं तत्पुरुषसमासस्य विषये एव वर्तते। तत्र सूत्रे अपि तत्पुरुषे इति शब्दः स्पष्टरूपेण उक्तः अस्ति। अतः एते सर्वेपि आदेशाः तत्पुरुषसमासस्य कृते एव। बहुव्रीहिसमासस्य विषये एतेषां प्रसक्तिः नास्ति। यतः यथा कुत्सितः उष्ट्रः अस्य सः, कश्चन अन्यः मनुष्यः यस्य उष्ट्रः कुत्सितः अस्ति। बहुव्रीहिसमासः अनेकमन्यपदार्थे इति सूत्रम्। अत्र अनेकमन्यपदार्थे इत्यत्र विद्यमानेन प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः इति वार्तिकेन कु इत्यस्य उष्ट्र इत्यनेन सह बहुव्रीहिसमासे कृते तत्र यद्यपि उत्तरपदम् अजादिः अस्ति, तथापि अत्र कु इत्यस्य कदादेशः न भवति। कु प्लस् उष्ट्र सवर्णदीर्घं कृत्वा कूष्ट्र इत्येव शब्दः सिद्ध्यति। अनेन प्रकारेण एते सर्वे नियमाः केवलं तत्पुरुषसमासस्य विषये एव प्रवर्तन्ते। तत्र केवलम् एकः एव अपवादः अस्ति। कापथ्यक्षयोः इति सूत्रं षष्ठाध्यायस्य तृतीयपादे विद्यमानम् इदं सूत्रम्। अस्मिन् सूत्रे सिद्धान्तकौमुद्यामुच्यते अक्षिशब्देन बहुव्रीहि वा इत्युक्ते केवलं कापथ्यक्षयोः इत्यस्मिन् सन्दर्भे अक्षिन् इति कश्चन नूतनः शब्दः, सूत्रे तु अक्ष इति अस्ति, कापथि अक्षयोः, परन्तु तत्र कौमुद्यां विशेषरूपेण उच्यते अक्षिन् इति शब्दस्य विषये बहुव्रीहि समासे अपि का अयम् आदेशः भवति। अतः कुत्सिते अक्षिणी, अक्षिन् इत्युक्ते नेत्रं, कुत्सिते अक्षिणी अस्य सः, अत्रापि बहुव्रीहि समासः अस्ति। अत्र तु कु प्लस् अक्षिन् इत्यत्र विकल्पेन कादेशे कृते काक्षः इति रूपं सिद्ध्यति। अत्रापि काचित् समासप्रक्रिया अस्ति, नस्तद्धितेति टिलोपः भवति, तदनन्तरं षच् प्रत्ययः भवति सर्वस्य ज्ञानं नापेक्षितम्। ये अग्रे किञ्चित् पठितुम् इच्छन्ति तेषां कृते इदं दत्तमस्ति, परन्तु सामान्यरूपेण कुत्सिते अक्षिणी यस्य सः, अत्र कु इत्यस्मात् अक्षिन् इति उत्तरपदे बहुव्रीहि समासे कु इत्यस्य विकल्पेन का आदेशे कृते काक्ष इति अपि शब्दः सिद्ध्यति। अनेन प्रकारेण कुत्सित इत्यस्मिन् अर्थे
यत्र यत्र तत्पुरुष समासे प्रामुख्येन बहुव्रीहि समासस्य एकमेव उदाहरणमासीत्, परन्तु तत्पुरुष समासे कुत्सित इत्यस्मिन् अर्थे कु इति शब्दः प्रयुज्यते, तत्र तत्र बहुषु स्थलेषु कु इत्यस्य भिन्नाः आदेशाः भवितुम् अर्हन्ति, तेषाम् अत्र अस्माभिः किञ्चित् अध्ययनं कृतम्। तदनन्तरम् अस्मिन्नेव सूत्रे कुगतिप्रादयः, तत्पुरुष समासस्य इदं सूत्रं कुगतिप्रादयः, अस्मिन्नेव सूत्रे काशिकाकारः वदति प्रायिकं हि इदं वचनम्। ह्यस्तनवर्गे अपि प्रायिकम् इति शब्दः अस्माभिः दृष्टः। प्रायिकम् इत्युक्ते कु इति शब्दः, कु इति अव्ययम् कुत्सित इत्यस्मिन् अर्थे प्रयुज्यते इति प्रायिकम्। कः अर्थः? प्रायेण बहुषु स्थलेषु कु इति शब्दः कुत्सितः इत्यस्मिन् अर्थे अवश्यं प्रयुज्यते, परन्तु तस्य अन्ये अपि अर्थाः भवितुम् अर्हन्ति। अतः नित्यमेव कु इत्यस्य अर्थः कुत्सितः इति भवेत् इति न इति अत्र आशयः। अंडरस्टैंड दिस पॉइंट। कुत्सित इत्यस्य तु कु इत्येव भवति, तत्र वादः नास्ति, परन्तु कु इति केवलं कुत्सित इत्यस्मिन् अर्थे प्रयुज्यते वा इति प्रश्ने कृते कु इत्यस्य कुत्सितम् इत्यस्मिन् अर्थे प्रयोगः प्रायिकः। इत्युक्ते केषुचन अन्येषु अर्थेषु अपि कु इत्यस्यैव प्रयोगः भवितुम् अर्हति। यथा ईषत्, ईषत् इत्युक्ते अल्प, किञ्चित् अल्परूपेण, ईषत् इत्यस्मिन् अर्थे अपि कु इत्येव पूर्वपदं प्रयुक्तं दृश्यते। इदानीम् ईषत् इत्यस्मिन् अर्थे यत्र यत्र कु इति शब्दः प्रयुज्यते, तत्र तत्र सर्वत्र हलादि उत्तरपदं भवेत्, अजादि उत्तरपदं भवेत्, केचन अन्ये विशेषशब्दाः भवेयुः, तत्र तत्र सर्वत्र कु इत्यस्य का इति आदेशः भवति। तदेव इदं मध्ये अस्माभिः त्यक्तम् एकं सूत्रम् ईषदर्थे। पूर्वस्मात् सूत्रात् का इत्यस्य अनुवृत्तिः भवति। ईषदर्थे कः अर्थः? ईषत् इत्यस्मिन् अर्थे कु इति शब्दः यदा प्रयुज्यते, तदा तस्य तत्पुरुषसमासस्येव इदं चिन्तनं प्रचलत् अस्ति। तत्र तत्पुरुषसमासे ईषद् इत्यस्मिन् अर्थे कु इति शब्दः यदा प्रयुज्यते, तदा सर्वत्र तस्य का इत्येव आदेशः भवति। कुत्सित इति शब्दे यथा अजादिः अस्ति चेदेव आदेशः, नो चेत् विशिष्टम् उत्तरपदमस्ति चेदादेशः, तादृशं चिन्तनमत्र नापेक्षते। सर्वत्र का इति आदेशः भवति। ईषत् मधुरं कु मधुरं का मधुरम्, ईषद् लवणं का लवणम्, ईषद् आम्लं का आम्लं, सवर्णदीर्घं कृत्वा काम्लम्, ईषत् पुरुषः का पुरुषः। अनेन प्रकारेण सर्वत्र ईषत् इत्यस्मिन् अर्थे यदा कु इति शब्दः प्रयुज्यते, तदा तस्य का इति आदेशः भवति। पूर्वं कुत्सितशब्दस्य कु आदेशस्य विषये यत्किमपि अस्माभिः उक्तं तद् ईषत् शब्दस्य विषये न प्रवर्तते इति अत्र स्मर्तव्यम्। अत्र केवलम् एकः एव विशिष्टः नियमः, सः अपि तत्रैव अग्रे पाठितः अस्ति। कवं चोष्णे इति सूत्रम् अस्माभिः पूर्वं विभाषापुरुष इति दृष्टं, तदनन्तरं कवं चोष्णे इति सूत्रं। सः एकः एव नियमः अत्र ईषद् इत्यस्य विषये प्रवर्तते। कः अर्थः? कवं च ऊष्णे, उष्ण इति शब्दः यदि उत्तरपदरूपेण विद्यते, तर्हि ईषद् इत्यस्मिन् अर्थे प्रयुक्तस्य कु इति शब्दस्य विकल्पेन कव इति आदेशः, देयर इज अ फुल व ओवर देयर, कव इति आदेशः भवति। पक्षे का इति आदेशः अपि भवति, पक्षे कद इति आदेशः अपि भवति। दैट इज द रीजन पाणिनि कीप्स दैट सूत्रम ऑल द वे एट द एंड। पूर्वस्मात् सूत्रात् कु इत्यस्य कद आदेशः, कु इत्यस्य का आदेशः, उभयोः अत्र अनुवृत्तिः, किञ्च अत्र कव इति तृतीयः अपि कश्चन आदेशः। अतः
उष्ण इति शब्दः उत्तरपदरूपेण विद्यते चेत् ईषद् अस्मिन् अर्थे प्रयुक्तस्य कुशब्दस्य का कद् कव इति त्रयः अपि आदेशाः, त्रयः इत्युक्ते एकस्मिन् स्थले एकः एव, परन्तु त्रयः विकल्पाः सन्ति इति आशयः। अतः ईषदुष्णम् इत्यस्य स्थाने नो चेत् ईषद् उष्णम् इत्यत्र समासे कृते कोष्णं का प्लस् उष्णं, तत्र का इति आदेशः, कवोष्णं कव प्लस् उष्णं कवोष्णं, नो चेत् कद् प्लस् उष्णं कदुष्णम्। अनेन प्रकारेण अत्र ईषत् इत्यस्मात् अनन्तरम् उष्ण इति शब्दः विद्यते चेत् ईषत् इत्यस्य कु इत्यनेन निर्देशे कृते तस्य अग्रे त्रयः आदेशाः भवितुम् अर्हन्ति। अतः इदानीम् अस्मिन् प्रकरणे अस्माभिः यत्किमपि दृष्टं कु इति आदेशप्रकरणे तस्य अयं संक्षेपः। कुत्सितम् इत्यस्मिन् अर्थे तत्पुरुषसमासे यत्र कु शब्दः प्रयुज्यते तत्र हलादौ उत्तरपदे किमपि न भवति, अजादौ उत्तरपदे कद आदेशः भवति, विशिष्टेषु उत्तरपदेषु अपि कुत्रचित् कद आदेशः भवति। त्रय इति उत्तरपदं, रथ इति उत्तरपदं, वद इति उत्तरपदं, जातौ गम्यमानायां तृण इति उत्तरपदम् इत्यत्र सर्वत्र कद इति आदेशः भवति। कुत्रचित् का इति आदेशः भवति, का पथः काक्षः इति उदाहरणद्वयम्। बहुव्रीहि समासे का इति आदेशः अक्षिन् इति उत्तरपदे भवति इति तत्र कौमुद्यां विशेषः काक्षः। अन्ते पुरुष इति उत्तरपदे विकल्पेन का आदेशः का पुरुषः कुपुरुषः इति रूपद्वयम्। एतत् सर्वं कुत्सितम् इत्यस्मिन् अर्थे प्रयुक्तस्य कुशब्दस्य विषये। इदानीम् ईषद् इत्यस्मिन् अर्थे प्रयुक्तस्य कुशब्दस्य तु सर्वत्र का आदेशः भवति, तत्र का मधुरं का लवणं काम्लम् इति भिन्नानि उदाहरणानि। उष्णम् इति उत्तरपदम् अस्ति चेत् तु कद का कव इति आदेशाः कदुष्णं कोष्णं कवोष्णम् इति तत्र रूपाणि सिद्ध्यन्ति। सो अत्र अनेन प्रकारेण कुत्सित तथा च ईषद् इत्येतयोः अर्थयोः विद्यमाने प्रयुक्तस्य कु इति शब्दस्य के आदेशाः भवति इति सर्वम् अस्मिन् लेखे मुख्यरूपेण उक्तम् अस्ति। तत्र अन्यः अपि कश्चन भिन्नः किञ्चित् भिन्नः विषयः अस्मिन्नेव लेखे उक्तः वर्तते। तत्र अस्मिन् लेखे अग्रे किम् इति कश्चन शब्दः सः अपि कुत्सितार्थे भवितुम् अर्हति इत्यस्मिन् विषये किञ्चित् विवरणं दत्तमस्ति। तत्र किं क्षेपे इति सूत्रम्, अनेन सूत्रेण द्वितीयाध्यायस्य प्रथमे पादे इदं सूत्रं विद्यते। अनेन सूत्रेण क्षेपः इत्युक्ते सः एव अर्थः, कुत्सा निन्दा इत्येव अर्थः, परन्तु अत्र कुत्सितः इति शब्दः नास्ति, अत्र ईषद् इति अपि किमपि नास्ति, अत्र कु आदेशः अपि नास्ति, केवलं कुत्सितः अर्थः। अतः अयं विषयः तस्मिन्नेव लेखे संस्थापितः स्यात्। तत्र किं क्षेपे इति सूत्रम्, अनेन सूत्रेण क्षेपः इत्युक्ते निन्दा घृणा कुत्सा इत्यस्य निर्देशार्थं किम् इति अपि पूर्वपदं प्रयुक्तं दृश्यते। किम् इत्येतत् इत्युक्ते किम् इति पूर्वपदं क्षेपे गम्यमाने इत्युक्ते कुत्सायां गम्यमानायां सुपासः समस्यते तत्पुरुषसमासः भवति इति अत्र काशिकाकारेण उक्तमस्ति। यथा कुत्सितः राजा निन्दितः राजा इति अर्थः। कुत्सितः राजा इत्यत्र किम् इति पूर्वपदं राजन् इति उत्तरपदम्। अत्र राजन् इत्यस्य अग्रे प्रक्रियां कृत्वा राजाः सखिभ्यश्च च इति टच् प्रत्यये प्राप्ते किं क्षेपे किमः क्षेपे इति सूत्रेण सः निषिध्यते। अतः किं प्लस् राजन् इत्यत्र किं राजा इति रूपं सिद्ध्यति। अनेनैव प्रकारेण कुत्सितः निन्दितः सखा इत्यत्रापि सखी इति मूलः शब्दः किं प्लस् सखी
किं सखा इति तत्र प्रथमा एकवचनस्य रूपं, किं सखी इति प्रातिपदिकं, किं सखा इति प्रथमा एकवचनस्य रूपं, अनङ्सौ इत्यनेन अनङ् आदेशे कृते अत्र रूपसिद्धिः भवति। यथा अत्रापि किं राजन् इति प्रातिपदिकं, किं राजा इति प्रथमैकवचनं, तथैव किं सखि इति प्रातिपदिकं, किं सखा इति प्रथमैकवचनं, उभयत्र राजाः सखिभ्यश्च च इत्यनेन प्राप्तस्य टच् प्रत्ययस्य किमक्षेपे इति निषेधः अस्ति। एतद् नावश्यकं, some extra information has been added, but it's okay to ignore all those things. अन्यदेकम् उदाहरणं कुत्सितः गौः, अत्र किम् इति पूर्वपदं, गो इति उत्तरपदं, किं गौः इति तत्र प्रथमैकवचनं सिद्ध्यति। अनेन प्रकारेण अस्मिन् लेखे आदौ कुत्सितः तथा ईषद् इत्येतयोः अर्थयोः विद्यमानस्य कु इति शब्दस्य भिन्नाः आदेशाः कथं भवितुम् अर्हन्ति इति उक्त्वा, तदनन्तरम् अन्ते क्षेपार्थे नो चेत् कुत्सितार्थे किम् इति शब्दः अपि तत्पुरुषसमासे भवितुम् अर्हति, अस्यापि कानिचन उदाहरणानि उक्तानि सन्ति। अत्र भवतां पुस्तके विद्यमानः 5सप्तत्यधिकशततमः अपि च 6सप्तत्यधिकशततमः पाठः समाप्तः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानौ 17-18 पाठौ एतयोः पाठयोः अनेक इति शब्दस्य सिद्धिः तथा च अस्य वाक्येषु कथं प्रयोगः भवति, अस्य रूपाणि कथं भवन्ति इत्यस्मिन् विषये किञ्चित् प्रतिपादितम् अस्ति। वेरी इंटरेस्टिंग टॉपिक। प्रारंभे तु अनेकः इत्यस्य कः अर्थः इति चेत् न एकः सर्वैः ज्ञायते। न एकः अनेकः इत्यत्र नय इति सूत्रेण नय तत्पुरुषसमासः सिद्ध्यति। नय इति शब्दस्य अर्थः कः इति चेत् तत्र पुस्तके किञ्चित् प्रौढभाषायाम् अर्थः उक्तः वर्तते। नय इत्यस्य अर्थः आरोपितत्वम् इत्युक्ते त्यक्तत्वम् इति अस्ति। नय एकः, त्यक्तः एकः इत्युक्ते एकत्वं त्यक्तम् इत्युक्ते तद् भिन्नं किमस्ति, बहुत्वमस्ति, तस्य ग्रहणं कृतम् इति आशयः। अतः न एकः इत्युक्ते आरोपित एकत्ववान्, त्यक्त एकत्ववान्, येन एकत्वं त्यक्तं सः इति अत्र आशयः वर्तते. It's only a complex language. There is nothing new that is being discussed over here. इदानीं पश्यामः तत्पुरुषसमासे उत्तरपदस्य प्राधान्यं विद्यते। उत्तरपदार्थप्रधानः तत्पुरुषः इति वयं वदामः। अतः अनेक इत्यत्र अपि उत्तरपदस्य प्राधान्यात् एक इति उत्तरपदरूपेण विद्यमानस्य शब्दस्य प्राधान्यं स्यात्। न एक इत्यत्र एक इति उत्तरपदम्, अतः तस्य प्राधान्यं स्यात्। अतः अनेक इति शब्दः यद्यपि तात्पर्यरूपेण बहुत्वस्य निर्देशं करोति, तथापि शाब्दबोधम् अनुसृत्य नो चेत् समासस्य नियमम् अनुसृत्य एकवचने एव तस्य प्रयोगः भवेत्। किमर्थमिति चेत् तत्र उत्तरपदस्य प्राधान्यम् अस्ति। उत्तरपदस्य प्राधान्यमस्ति, तत्र उत्तरपदरूपेण विद्यमानः एक इति शब्दः संख्यायाः अर्थे तु एकत्वे एव प्रयुज्यते। एक इति शब्दस्य केवलम् एकवचनस्यैव रूपाणि भवन्ति। अतः अनेक इति शब्दः तत्पुरुषसमासेन निर्मितः अस्ति, तत्र उत्तरपदस्य प्राधान्यं विद्यते इति सर्वं विचिन्त्य शाब्दबोधरूपेण अनेक इति शब्दः एकवचने एव प्रयोक्तव्यः। इत्युक्ते अनेक इति शब्दस्य अनेकः जनाः एतादृशः प्रयोगः करणीयः। This is something radically different than what we all are used to, but I'll come to the
more common prayogas in a minute. So tatra अनेकः जनाः इति प्रयोगः साधुः इति अत्र आशयः अस्ति. एक इति शब्दस्य सर्वनामसंज्ञा अपि अस्ति. सर्वादिगणे तस्य निर्देशः तस्य ग्रहणं भवति. अतः अनेक इति शब्दस्य अपि सर्वनामसंज्ञा भवति. उत्तरपदप्रधानत्वात् उत्तरपदस्य ये केऽपि गुणाः ते सर्वे अनेकशब्दस्य विषये अस्माभिः स्वीकर्तुं शक्यन्ते. अतः अनेकशब्दस्य अपि सर्वनामसंज्ञा अस्ति. अतः अनेक इत्यस्य पञ्चम्याः रूपम् अनेकस्मात्, सप्तम्याः रूपम् अनेकस्मिन्, चतुर्थ्याः रूपम् अनेकस्मै इत्येतानि एव रूपाणि भवन्ति, परन्तु बहुवचने प्रयोगः न भवति. अतः अनेकः जनाः, अनेकस्मिन् गृहेषु, अनेकस्मै ब्राह्मणेभ्यः, अनेकस्मात् वृक्षेभ्यः आदयः व्याकरणरूपेण साधुप्रयोगाः इति अत्र निर्णयः. अस्मिन्नेव सन्दर्भे नागेशेन उच्यते एवं च अनेके इति बहुवचनम् असाधु इति बोध्यम्. अनेके जनाः, अनेके छात्राः इत्यत्र अनेके इति शब्दः असाधु अस्ति, अनेकः जनाः इति वक्तव्यम् इति अत्र नागेशस्य आशयः. इदानीं पश्यामः, एक इति शब्दः संस्कृते केवलं संख्या इत्यस्मिन् अर्थे न प्रयुज्यते, अपि तु बहुषु अर्थेषु तस्य प्रयोगः भवति. यथा एकः इति शब्दः अन्यः, प्रधानः, केवलः, साधारणः, समानः, अल्पः इति भिन्नेषु अर्थेषु प्रयुज्यते. तत्र अमरकोशे अपि एते सर्वे अर्थाः परिगणिताः वर्तन्ते. एतेषु अन्येषु अर्थेषु इत्युक्ते संख्यावाचकम् अर्थं विहाय अन्येषु अर्थेषु तु एकशब्दस्य त्रिषु अपि वचनेषु रूपाणि भवन्ति. केवलं संख्या इत्यस्मिन् अर्थे एव एकवचनस्य रूपाणि भवेत् इति नियमः. अतः एतेषु अन्येषु अर्थेषु एकशब्दस्य त्रिषु लिङ्गेषु रूपाणि भवन्ति. अतः तस्मात् सिद्धः अनेकः शब्दः तस्यापि त्रिषु लिङ्गेषु त्रिषु वचनेषु इति मुख्यं, त्रिषु वचनेषु रूपाणि भवन्ति. अतः अनेके छात्राः इति प्रयोगः अवश्यं साधुत्वं प्राप्नोति, परन्तु तत्र अनेके इत्यत्र विद्यमानः एक इति शब्दः संख्यार्थे नास्ति, अपि तु अन्यस्मिन् अर्थे अस्ति, यतः प्रधानः इत्यस्मिन् अर्थे. अतः अप्रधानाः छात्राः इत्यस्मिन् अर्थे अनेके छात्राः इति प्रयोगः अवश्यं सम्भवति. अतः अस्माभिः इदानीं किं दृष्टम्? मेनी पीपल इत्यस्मिन् अर्थे प्रयोगः करणीयः चेत् अनेकः जनाः इति प्रयोगः इष्यते, इति प्रयोगः साधुतरः. अनेके जनाः इति अपि प्रयोगः साधु, परन्तु तत्र मेनी इति अर्थः नास्ति. एकशब्दस्य अन्ये ये केऽपि अर्थाः सन्ति, प्रधान, केवल, समान, तस्मिन् अर्थे अनेके इति शब्दस्य प्रयोगः भवितुम् अर्हति. एतत् सर्वं तत्पुरुषसमासस्य विषये. इदानीम् अनेक इति शब्दः बहुव्रीहिसमासेन अपि सम्भवति. न विद्यते एकः अस्मिन् अनेकमन्यपदार्थे, न विद्यते एकः अस्मिन् इति वृत्त्या तत्र अनेकमन्यपदार्थे इत्यत्र नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः इति वार्तिकेन नय बहुव्रीहिसमासः भवति. तत्र अनेकः गणः इति एक उदाहरणार्थः प्रयोगः. सः गणः यस्मिन् एकः न विद्यते, a set which has many members, सः गणः यस्मिन् एकः एव न वर्तन्ते, अधिकाः पदार्थाः वर्तन्ते, सः अनेकः गणः. बहुव्रीहि समासे अन्य पदार्थस्य प्राधान्यम् अस्ति. अनेकः गणः इत्यत्र गणस्य निर्देशः भवति, एकस्य निर्देशः न भवति, गणस्य निर्देशः भवति. अन्य पदार्थस्य प्राधान्यमस्ति. अतः अत्र अनेक शब्दस्य विशेष्यम् अनुसृत्य द्वित्वं वा बहुत्वम् अवश्यं सम्भवति. So the problem we landed in the Tatpurusha Samasa, that does not exist over here. अत्र विशेष्यं बहुवचने अस्ति चेत् अत्र अनेक शब्दः अपि बहुवचने भवितुम् अर्हति.
But we get into a different problem. अत्र अनेकशब्दस्य सर्वनामसंज्ञा न सम्भवति. किमर्थं? तत्र तत्पुरुषसमासे अनेक इति शब्दस्य उत्तरपदार्थप्राधान्यत्वात् एक इति शब्दस्य सर्वनामसंज्ञा आसीत्, अतः अनेकशब्दस्य सर्वनामसंज्ञा प्राप्ता. अत्र तु अन्यपदार्थस्य प्राधान्यमस्ति, अतः एक इति शब्दस्य सर्वनामसंज्ञा भवेत् उत न भवेत् तस्य अत्र न कोऽपि सम्बन्धः. अतः अत्र अनेकशब्दस्य सर्वनामसंज्ञा न भवति. अतः अत्र देवशब्दसदृशानि अनेकः, अनेकौ, अनेकाः इति रूपाणि भवन्ति. अतः अत्र अनेकाः गणाः इति प्रयोगः सम्भवति. न विद्यते एकः एतेषु सर्वेषु गणेषु. So many groups, none of which is a singleton. अनेकाः गणाः इत्युक्ते भिन्नाः गणाः, प्रत्येकस्मिन् गणे अधिकाः पदार्थाः वर्तन्ते, अधिकाः अवयवाः वर्तन्ते इति अत्र आशयः. वस्तुतस्तु न बहुव्रीहि समासेन सिद्धः अनेक इति शब्दः साहित्ये बहु विरलतया प्रयुक्तः दृश्यते. सामान्यरूपेण यत्र यत्र अनेक इति शब्दः अस्माभिः भाषायां दृश्यते, श्रूयते, उपयुज्यते, तत्र सर्वत्र तत्पुरुषसमासः एव अस्ति. बहुव्रीहिसमासस्य बहु न्यूनानि उदाहरणानि साहित्ये वर्तन्ते. एकम् उदाहरणं पुस्तके दत्तमस्ति, तदपि स्मृतौ विद्यमानम्. आकाशमेकं हि यथा घटादिषु पृथक् भवेत् तथा आत्मा एकः अपि अनेकः. सरलः अर्थः. आत्मा एकः अपि अनेकः. अत्र विद्यमानः अनेक इति शब्दः बहुव्रीहिसमासेन सिद्ध्यति इति अत्र केवलं कानिचन एव उदाहरणानि सन्ति इति आशयः. इदानीं संख्यार्थं विहाय अन्येषु अर्थेषु यदा एकशब्दः प्रयुज्यते तदा यथा तत्पुरुषसमासः सम्भवति तथैव अत्र बहुव्रीहिसमासः अपि सम्भवति. अत्र त्रिषु लिङ्गेषु, त्रिषु वचनेषु रूपाणि अवश्यं प्रवर्तन्ते, परन्तु सः भिन्नः विषयः. इदानीं तस्य चर्चायाः न किमपि कारणं, केवलं निर्देशः करणीयः इति अत्र मया सः विषयः, सः बिन्दुः उक्तः अस्ति. इत्युक्ते व्हाट इज द समरी, कः संक्षेपः इति चेत् संख्यात्वे विद्यमानः यः एकशब्दः, अन्येषु अर्थेषु विद्यमानस्य एकशब्दस्य चिन्तनं मास्तु. संख्यार्थे विद्यमानः यः एकशब्दः तस्य तत्पुरुषसमासे सर्वनामता अस्ति, परन्तु एकवचनम्. अतः अनेकः जनाः इति साधुप्रयोगः. बहुव्रीहिसमासे तु बहुवचनं भवितुम् अर्हति, परन्तु सर्वनामसंज्ञा नास्ति. अतः अनेकाः जनाः भिन्ने अर्थे, अनेकः जनाः इत्यस्मिन् अर्थे न, परन्तु भिन्ने अर्थे विरलाः प्रयोगाः, परन्तु थियोरेटिकली तादृशं रूपं सम्भवति. अनेकाः जनाः. अस्माभिः तु किं रूपं प्रामुख्येण प्राचुर्येण प्रयुज्यते इति चेत् अनेके जनाः, अनेके छात्राः, एतद् रूपम् अस्माभिः बहुवारं प्रयुक्तं दृश्यते, प्रयुज्यते, श्रूयते. कविभिः शिष्टैः अपि अस्य प्रयोगः कृतः अस्ति. अतः अनेके, मेनी इत्यस्मिन् अर्थे अनेके इति शब्दः तत्पुरुषसमासे बहुवचने अवश्यं प्रयुक्तः दृश्यते. माघेन तस्य प्रयोगः कृतः अस्ति. श्यामास्तोत्रे न्यासे कानिचन उदाहरणानि पुस्तके दत्तानि सन्ति. सर्वत्रापि अनेके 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 इति वक्तुम् इति दृश्यते. लौकिकभाषायाम् अपि अनेके जनाः इति अवश्यं वक्तुं शक्यते इति प्रयोगः प्राचुर्येण दृश्यते. तर्हि इदानीम् अनेके जनाः इत्यस्य साधुत्वं कथम्? सामान्यरूपेण इदानीम् अस्माभिः यत् किमपि चिन्तनं कृतं तेन प्रकारेण तु अनेके जनाः इत्यस्य साधुत्वं न सम्भवति. तर्हि अनेके जनाः इत्यस्य साधुत्वं कथं? स्थितस्य गतिः चिन्तनीया. Whatever is being employed has to be justified. तर्हि अनेन नियमेन अनेके इति शब्दस्य साधुत्वं कथम् इति चेत् तत्र केचन उपायाः वर्तन्ते. सर्वप्रथमं तु शब्दकौस्तुभे
भट्टोजी दीक्षितेन विरचितः महाभाष्यस्य व्याख्यानरूपेण विद्यमानः अयं ग्रन्थः शब्दकौस्तुभः इति। अस्मिन् ग्रन्थे सः किं वदति? एकशेषत्वम् आश्रित्य साधुता वक्तव्या इत्युक्ते वृक्षश्च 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 वृक्षाः इति वयं वदामः. द टेक्निकल नेम ऑफ दिस प्रोसेस इज कॉल्ड एकशेष. सामान्यरूपेण वयं किं वदामः? अयमेकः वृक्षः, अयमेकः वृक्षः, अयमेकः वृक्षः, अयमेकः वृक्षः, एते सर्वे वृक्षाः. The way a grammarian will talk about it is vrukshascha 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 vrukshaha. The process is called ekashesha. अनेनैव प्रकारेण अनेकश्च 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 अनेकाः अनेके इति तत्र बहुवचनं स्वीकर्तव्यम्. अनेकश्च अनेकश्च अनेकश्च. So now we have multiple of anekas, and because it acts as a sarvanama, तत्र अनेके इति रूपं भवति. अतः अनेकश्च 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 अनेके इति कथञ्चित् समाधानं दत्तमस्ति. तत्र द्वितीयं समाधानं दुर्घटवृत्तौ दीयते. वाक्यं पश्यामः. शाब्दार्थस्य आरोपितैकत्वेपि पदार्थस्वरूपं तु अन्यतसंख्यावत्वम् एव इत्यतः तत्स्वरूपम् अवलम्ब्य द्वित्वबहुत्वादयः साधनीयाः. सरलमस्ति, क्लिष्टरूपेण लिखितमस्ति. कः अर्थः? अनेक इति शब्दे उत्तरपदरूपेण विद्यमानः एकशब्दः एकवचने एव प्रयुज्यते इति सत्यम्. परन्तु अनेकशब्दस्य अर्थः, तस्य स्वरूपं किम् इति चेत् बहवः इत्येव तत्र तस्य शब्दस्य स्वरूपम्. अतः पदार्थस्वरूपं दृष्ट्वा इट इज ए कंप्लीटली ऑपोजिट ऑफ एक. सो पदार्थस्वरूपम् अवलम्ब्य अन्यानि वचनानि भवितुम् अर्हन्ति इति आशयः. अंडरस्टैंड दिस पॉइंट. बहु तथा अनेक इत्येतयोः मध्ये कः भेदः? बहु मीन्स थ्री और मोर. अतएव वयं वदामः एकवचनं द्विवचनं बहुवचनं. द्वौ एव पदार्थौ स्तः चेत् बहु इति वक्तुं न शक्यते. बहु इत्युक्ते थ्री और मोर. परंतु अनेक इत्युक्ते न एक. सो टू और मोर कैन बी कॉल्ड एज अनेक. अतएव भिन्नासु भाषासु हिंदी भाषायां यथा यत्र द्विवचनं न वर्तते तत्र एकवचनम् अनेकवचनम् इति प्रयोगः दृश्यते. परन्तु अत्र द्विवचनम् अपि अस्ति, अतः एकवचनं द्विवचनं बहुवचनम् इति प्रयोगः क्रियते. अतः अनेक इति शब्दस्य स्वरूपं तस्मिन् शब्दे विद्यमानम् अर्थं दृष्ट्वा तस्य सामर्थ्यात् तस्य द्वित्वं बहुत्वं भवितुम् अर्हति. अनेक इति पदस्य न एकम् इति स्वरूप सामर्थ्यात् तस्य बहुत्वम् इति आशयः. अस्मिन्नेव सन्दर्भे दुर्घटवृत्तौ अग्रे उच्यते. अगेन दिस लुक्स कॉम्प्लेक्स बट इट इज वेरी इजी. जहद्धर्मत्वात् शाब्द प्रवृत्तेः बहुवचनं शब्दः हि क्वचित् क्वचित् स्वधर्मं हित्वा धर्मान्तरम् उपादत्ते. यथा अमित्रः इत्यत्र मित्रशब्दः धर्मश्च लिङ्गरूपः वचनरूपः वा स्यात्. शब्दः क्वचित्, समटाइम्स कुत्रचित् शब्दः स्वधर्मं हित्वा स्वधर्मं परित्यज्य स्वधर्मं विहाय अन्यस्य धर्मस्य ग्रहणं करोति. शब्दस्य धर्मः इत्युक्ते किं? तस्य वचनं, तस्य लिङ्गम्. So sometimes a word which is inherently in the pullinga can be used in strilinga when it undergoes a samasa or when it undergoes some other operations. कुत्रचित् केवलम् एकवचने प्रयुक्तः शब्दः समासादन्तरं बहुवचने द्विवचने वा प्रयोक्तुं शक्यते. अतः शब्दः क्वचित् क्वचित् स्वधर्मम् इत्युक्ते स्वलिङ्गं स्ववचनं वा त्यक्त्वा धर्मान्तरं स्वीकरोति. उदाहरणमपि तेन दत्तमस्ति. अमित्रः न विद्यते मित्रं यस्य. अमित्रः, तत्र मित्रम् इति नपुंसकलिङ्गे, परन्तु अमित्रः इत्यत्र मित्रः इति पुल्लिङ्गे शब्दः प्रयुज्यते. तत्र लिङ्गं त्यक्तम्. अनेनैव प्रकारेण अत्रापि एक इति शब्दः यद्यपि एकवचने तथापि स्वधर्मं त्यक्त्वा बहुवचने तस्य प्रयोगः भवति. सः एव जहत् धर्म. जहत् मीन्स टू लीव, टू कीप असाइड. जहत् धर्म इत्यस्य आशयः. तत्र अग्रे किञ्चित् अन्यदपि उच्यते.
अध्यारोपित बहुत्वात् बहुवचनम। सरलम वाक्यम, एक इत्य अनेक इत्यस्मिन् शब्दे बहुवचनस्य अध्याहारः करणीयः। किमर्थं करणीयः इति चेत् अर्थानुरूपः सः एव अध्याहारः भवितुम् अर्हति। यू फोर्सफुली इम्पोज अ मीनिंग बिकॉज दैट्स व्हाट इट मेक्स सेंस। सो अध्यारोपित बहुत्वात् बहुवचनं स्वीकृत्य तदनन्तरं सर्वनाम संज्ञा तु अस्ति एव, अतः बहुवचने अनेके इति प्रयोगः भवेत् इति आशयः। अनेन प्रकारेण अनेके जनाः इत्यस्य साधुत्वम् अत्र अस्मिन् पाठे ज्ञापितम् अस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य सप्तदशाधिकशततमस्य अष्टादशाधिकशततमस्य च पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः चतुस्सप्तत्यधिकशततमः पाठः अपराध इत्यस्य शब्दस्य समासे कथं प्रयोगः भवति इत्यस्मिन् विषये किञ्चित् प्रतिपादयति। तत्र आदौ निरपराधः तथा अनपराधः इति द्वयोः शब्दयोः विषये किञ्चित् विवरणं दत्तमस्ति। अनपराधः इत्युक्ते कः? न विद्यते अपराधः यस्य सः नए बहुव्रीहि अस्ति, न अपराध अनपराध। निरपराधः इत्युक्ते कः? निर्गतः अपराधः यस्मात् सः निरपराधः, नो चेत् निष्क्रान्तः अपराधात् इति वार्तिकेन अस्य समासस्य सिद्धिः भवति। तत् किमपि नावश्यकं, केवलम् अत्र विग्रहवाक्यं स्मरणे स्थापनीयम्। अनपराधः इत्युक्ते न विद्यते अपराधः, निरपराधः इत्युक्ते निर्गतः अपराधः यस्मात् सः। कः भेदः इति चेत् सामान्यभाषायां येन अपराधः नैव कृतः इति पूर्वमेव ज्ञातं सः अनपराधः, परन्तु अनेन अपराधः कृतः वा इति संशये जाते, तदनन्तरम् इन्वेस्टिगेशन् इत्यादि किमपि क्रियते, तदनन्तरम् अन्ते इनोसेंट नॉट गिल्टी इति निर्णयः दीयते, सः निरपराधः। So somebody who gets into trouble, some people believe that he has committed a crime, and then finally it is revealed that he is innocent. Such a person we refer as niraparadha. अनपराध इत्युक्ते अपराधमेव न कृतवान् इति आशयः। निरपराधः अनेन अपराधः कृतः वा इति संशये जाते, तदनन्तरं परीक्षायाः अनन्तरम् अनेन अपराधः न कृतः इति निर्णयः यस्य विषये क्रियते सः निरपराधः। इदानीं निरपराधः इति शब्दस्यैव अर्थे निरपराधी इति कश्चन शब्दः भाषायां प्रयुक्तः दृश्यते। तत्र निरपराधी इति शब्दः कथं सिद्ध्यति इति चेत् तत्र सोपानद्वयम् अङ्गीक्रियते। सर्वप्रथमं तु निर्गतः अपराधः निरपराधः इति तत्पुरुषसमासः स्वीक्रियते। इदं दृश्यताम्। पूर्वमपि निरपराधः इति शब्दः अस्माभिः साधितः आसीत्, परन्तु सः बहुव्रीहि निर्गतः अपराधः यस्मात् सः तद् भिन्नम्। इदानीम् अस्माभिः किं क्रियते? निर्गतः अपराधः। We are talking about अपराध which has gone. We are not talking about the person committing or not committing the अपराध. निर्गतः अपराधः सः निरपराधः। निर्गतः अपराधः निरपराधः अत्र प्रादितत्पुरुष समासः, अत्र समानाधिकरणम् अपि अस्ति, अतः कर्मधारय समासः। अतः अत्र निरपराध, दिस वर्ड इंडिकेट्स द क्राइम, इट डज नॉट इंडिकेट द पर्सन कमिटिंग और नॉट कमिटिंग द क्राइम। सो अत्र निर्गतः अपराधः इति निरपराधः इति समासवृत्तिः। तदनन्तरं निरपराधः इत्युक्ते निर्गतः अपराधः यस्य अस्ति सः निरपराधी इति तद्धितवृत्तिः। तद् अस्य अस्ति इत्यस्मिन् अर्थे इमि प्रत्ययः भवति।
दण्डः अस्य अस्ति इति दण्डिन् इत्यनया एव पद्धत्या निरपराधः अस्य अस्ति सः निरपराधी इति तद्धितवृत्तिः स्वीक्रियते। कः अर्थः? अत्र वृत्तिद्वयं स्वीकृत्य आदौ समासवृत्तिः तदनन्तरं तद्धितवृत्तिः, अनेन प्रकारेण वृत्तिद्वयं स्वीकृत्य अत्र निरपराधी इति शब्दः सिद्ध्यति। अस्यैव समानः एव अर्थः, निरपराधः इत्यस्य यः अर्थः सः एव निरपराधी इत्यस्य अपि अर्थः। निरपराधः इति शब्दः, पुनरेकवारं वदामि, दिस् इस् इम्पोर्टेण्ट्। निरपराधः इति शब्दः तु निर्गतः अपराधः यस्मात् सः इति एकया एव वृत्त्या सिद्ध्यति, परन्तु निरपराधी इति शब्दः वृत्तिद्वयस्य आश्रयणेन सिद्ध्यति। इदानीम् एतत् सर्वं सम्यक् अस्ति, परन्तु भाष्ये किञ्चित् विशिष्टं वाक्यम् अस्मिन् सन्दर्भे विद्यते। वर्णो वर्णेन इति सूत्रे भाष्यकारः ब्रूते, इह हि सर्वे मनुष्याः अल्पेनाल्पेन महतो महतोऽर्थान् आकाङ्क्षन्ति। एकेन माशेन शतसहस्रम्, एकेन कुद्दालकेन खारिसहस्रम्। तत्र कर्मधार्य प्रकृतिभिः मत्वर्थ्यैः अभिधानम् अस्तु बहुव्रीहिणा इति बहुव्रीहिणा भविष्यति लघुत्वात्। भाष्यकारेण अत्र किमुक्तमस्ति? इह सर्वे अपि मनुष्याः अल्पेन अल्पेन महतः महतः अर्थान् आकाङ्क्षन्ति. Everybody wants to give little and take as much as possible, maximum benefit out of smallest thing that they want to give. एकेन माशेन, small grain, एकं माशं दत्वा शतसहस्रम् अपेक्षते. एकं कुद्दालकेन, कौडी, एकं कुद्दालकं दत्वा खारिसहस्रम् अपेक्षते। अनेन प्रकारेण यत्र एकया एव वृत्त्या, इत्युक्ते केवलं समासवृत्त्या अपि निरपराधः इति शब्दः सिद्ध्यति, तर्हि वृत्तिद्वयस्य आश्रयणेन निरपराधी इति शब्दः किमर्थं प्रयोक्तव्यः इति तत्र तेन प्रश्नः कृतः अस्ति। Do the derivation in the as simplest manner as you can. आदौ कर्म धारय, तदनन्तरं मत्वर्थीय, तद्धितार्थः, इत्येतयोः द्वयोः सोपानयोः अपेक्षया एकेन बहुव्रीहिणा एव यदि तादृशः एव शब्दः अर्थः वा लभ्यते तर्हि बहुव्रीहिणा भविष्यति लघुत्वात्. सो यूज बहुव्रीहि ओनली एंड डोंट बॉदर अबाउट टू स्टेप्स इति तत्र आशयः। अस्मादेव भाष्यात् वैयाकरणैः व्याकरणशास्त्रे कश्चन न्यायः, कश्चन नियमः, कश्चन सिद्धान्तः स्वीकृतः अस्ति। न कर्मधारयात् मत्वर्थीयः बहुव्रीहिश्चेत् तदर्थ प्रतिपत्तिकरः। कः अर्थः? यदि बहुव्रीहि समासेन कश्चन शब्दः सिद्ध्यति तर्हि तस्मिन् एव अर्थे नूतन शब्दः कर्मधारय समासः तदनन्तरं मत्वर्थीय समासः इति द्वयोः सोपानयोः आधारेण नैव साधनीयः इति अत्र आशयः। कर्मधारयात् मत्वर्थीयः न कदा बहुव्रीहि तदर्थ प्रतिपत्तिकरः, तस्मिन्नेव अर्थे बहुव्रीहि अस्ति चेत् कर्मधारय समासात् मत्वर्थीय प्रत्ययं कृत्वा यः अर्थः लभ्यते सः एव अर्थः केवलं बहुव्रीहि समासेन लभ्यते चेत् बहुव्रीहि समासः एव करणीयः इति अत्र आशयः। एकया वृत्त्या एव इष्टरूपस्य सिद्धौ वृत्तिद्वयस्य आश्रयणेन किम् इति आशयः। अतः सः निरपराधी अस्ति इत्यस्य स्थाने सः निरपराधः अस्ति इति बहुव्रीहि समास घटितः शब्दः एव उचिततरः। इदानीं किमस्ति? मत्वर्थीय इत्युक्ते तद्धित प्रत्ययः अस्ति द्वितीय सोपाने विद्यमानः, सः कुत्रचित् भिन्नस्य अर्थस्य निर्देशार्थम् अपि प्रयुज्यते। इत्युक्ते कुत्रचित् नित्यं करोति इत्यस्मिन् अर्थे अपि सः इनि प्रत्ययः भवितुम् अर्हति। एतादृशेषु स्थलेषु
when you want to express some additional meaning, किञ्चित् अधिकः अर्थः वक्तव्यः, तत्र एतादृशं सोपानद्वयं स्वीकर्तुं शक्यते। किमर्थं? सामान्यरूपेण केवलं बहुव्रीहि समासः क्रियते चेत् अयम् अधिकः अर्थः तत्र न लभ्यते। केवलं तद् अस्य अस्ति इत्येव अर्थः अस्ति चेत् सोपानद्वयस्य न प्रयोजनं, परन्तु तद् अस्य नित्यम् अस्ति इति कश्चन भिन्नः अर्थः, सः अपि तेनैव सूत्रेण सिद्ध्यति। तादृशः अर्थः अस्माभिः स्वीकरणीयः चेत् सोपानद्वयस्य आश्रयः स्वीकर्तुं शक्यते। अतः मतुप् प्रत्ययेन कश्चन अधिकः अर्थः अपि निर्दिश्यते चेत् बहुव्रीहि समासेन तस्य निर्देशः न संभवति। अतः तत्र सोपानद्वयं कर्तुं शक्यते। तत्र कर्मधारयाद् मत्वर्थीयः उचितः एव। यथा नित्यं निरपराधः अस्य अस्ति, 5-6 times he is accused and every time he is found to be innocent, नित्यं निरपराधः यस्य अस्ति सः निरपराधी। अत्र नित्यम् इति अधिकः अर्थः मतुप्रत्ययेन निर्दिश्यते। अतः एतेषु स्थलेषु निरपराधी इति शब्दः अवश्यम् उचितः। परन्तु केवलम् अपराधः अस्य अस्ति, निरपराधः अस्य अस्ति इति वदामश्चेत् तत्र निरपराधः इति बहुव्रीहि समासनिर्मितः शब्दः एव उचितः इति अत्र आशयः। अनेनैव प्रकारेण निर्दोषी, निरुपयोगी, दीर्घकेशी इति भिन्नाः शब्दाः अस्माभिः प्रयोक्तव्याः इत्युक्ते केवलम् अधिकः अर्थः अस्ति चेदेव एते सर्वे द्वयोः सोपानयोः आधारेण सिद्धाः। आदौ समासवृत्तिः तदनन्तरं तद्धितवृत्तिः इति कृत्वा एते सर्वे ये शब्दाः सिद्ध्यन्ति, निर्दोषः अस्य अस्ति सः निर्दोषी, निरुपयोगः अस्य अस्ति सः निरुपयोगी, एते सर्वे शब्दाः कदा प्रयोक्तव्याः? तत्र नित्यं नो चेत् कश्चन तादृशः अन्यः अधिकः अर्थः अस्ति चेदेव एते शब्दाः प्रयोक्तव्याः। तथा नास्ति चेत् एतेषां स्थाने निर्दोषः, निरुपयोगः, दीर्घकेशः इति शब्दाः प्रयोक्तव्याः इत्येव अत्र आशयः। अतः यत्र यत्र शक्यं तत्र तत्र एकया वृत्त्या एव, इत्युक्ते बहुव्रीहि समासेन एव शब्दस्य निर्माणं करणीयं। यत्र कश्चन अधिकः अर्थः अपेक्ष्यते तत्र तु वृत्तिद्वयस्य आश्रयणम् अपि न दोषाय इति सर्वं भिन्नैः उदाहरणैः सह अस्मिन् लेखे निर्दिष्टम् अस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 74अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 3अधिकशततमः पाठः विशिष्टानां समस्तपदानां विग्रहं दर्शयति। So this lesson extremely easy. It lists certain words and their vigraha and a minor transformation that happens in that vigraha or in that samasa. तत्र पश्यामः विश्व इति शब्दः केषुचन स्थलेषु पूर्वपदरूपेण यत्र विद्यते तत्र तस्य दीर्घादेशः भवति इति अत्र प्रथमं विधानम्। विश्व इति शब्दस्य कासुचित् संज्ञासु, संज्ञा इत्युक्ते विशिष्टे संदर्भे प्रयुक्तः शब्दः, कासुचित् संज्ञासु विशिष्टे अर्थे प्रयुक्तः शब्दः कासुचित् संज्ञासु दीर्घः भवति। यथा विश्वस्य वसुः इत्यत्र विश्वावसुः इति दीर्घः भवति। तत्र षष्ठाध्यायस्य तृतीये पादे इदं सूत्रं वर्तते, विश्वस्य वसुराटोः। विश्वस्य वसुराटोः इत्यनेन विश्वशब्दस्य वसु इत्यस्मिन् उत्तरपदे दीर्घः भवति। So in this sequence, विश्वस्य वसुराटोः नरे संज्ञायां मित्रे चर्षौ इति त्रिषु सूत्रेषु कश्चन दीर्घः उक्तः अस्ति। एतेषां सूत्राणाम् एकम् एकम् उदाहरणं। तदनन्तरं च किञ्चित् पूर्वं वले, मतौ बहुवचो नजिरादीनां, शरादीनां च इति त्रिषु सूत्रेषु अपि किञ्चित् दीर्घः उक्तः अस्ति। तस्य एकम् एकम् उदाहरणम् इत्येव अत्र अस्मिन् लेखे परिगणितमस्ति। अतः विश्वावसुः इत्यत्र विश्वस्य वसुराटो इति दीर्घः। विश्वानरः इत्यत्र अग्रिमं सूत्रं नरे संज्ञायाम् इति दीर्घः।
विश्वानरः इति कश्चन मनुष्यः संज्ञा अस्ति, a name of a person or a jati or an animal, we call it as a samnya. So विश्वानरः इति संज्ञा अस्ति, तत्रापि विश्व इति पूर्वपदं, नर इति उत्तरपदं, विश्वानरः, विश्वस्य नरः इति विग्रहः भवितुमर्हति, विश्वानरः इति भवितुमर्हति। विश्वामित्रः, विश्वः, विश्वम मित्रम् अस्य सः विश्वामित्रः, वेरी वेल नोन वर्ड। ऋषेः नाम अस्ति, मित्रे चर्षौ, सो ऋषेः निर्देशार्थं मित्र उत्तरपदे दीर्घः भवति। एतानि सर्वाणि केवलं सूत्राणि स्मरणे स्थापनीयानि, अर्थः तत्र पुस्तके दत्तः नास्ति। विश्वामित्रः इत्यत्र विश्वशब्दस्य दीर्घः भवति, मित्रे उत्तरपदे ऋषौ अभिधेये दीर्घः। सर्वत्रापि अत्र संज्ञा नास्ति चेत् दीर्घः न भवति, विश्ववसुः, विश्वनरः, विश्वमित्रः इति अपि तत्र प्रत्युदाहरणानि भवितुम् अर्हन्ति। So these three sutras 63128 अत्र पश्यामः। 63128 इत्यत्र विश्वावसुः, नरे संज्ञायाम् इत्यत्र विश्वानरः, मित्रे चर्षौ इत्यत्र विश्वामित्रः इति अत्र भवितुम् अर्हति। वलच् इति तद्धित प्रत्ययः कश्चन अस्ति। इदानीं पूर्वं विद्यमानानि सूत्राणि, वले, मतौ, शरादीनाम् इति त्रीणि सूत्राणि। वलच् इति कश्चन तद्धित प्रत्ययः अस्ति, तद् अस्य अस्ति, इट् बिलोङ्ग्स् टु समथिङ्ग्, तद् अस्य अस्ति, अस्मिन् अर्थे एव वलच् इति शब्दः प्रयुज्यते, वलच् इति प्रत्ययः प्रयुज्यते। तत्र अस्मिन् प्रत्यये परे अपि दीर्घः भवति। अतः कृषिः अस्य अस्ति, कृषिकः, कृषिः अस्य अस्ति, कृषीवलः इति शब्दः सिद्ध्यति। अत्रापि रजकृष्या सुतिपरिषदो वलच् इति सूत्रेण वलच् प्रत्ययः नापेक्षते, केवलम् अधिकज्ञानार्थं दत्तमस्ति। 63118 वले इति सूत्रेण दीर्घः भवति, सो दैट पार्ट नीड्स टू बी रिमेम्बर्ड। वले इति सूत्रेण अत्र दीर्घः भवति, कृषीवलः इति उदाहरणम् इति अत्र प्रयोगः। अग्रे मतुप्, पुनरेकवारं तस्मिन्नेव अर्थे, तद् अस्य अस्ति इत्यस्मिन् अर्थे मतुप् इति प्रत्ययः वर्तते, तद् अस्मिन् अस्ति इत्यस्मिन् अर्थे अपि मतुप् प्रत्ययः विद्यते। तस्य मतुप् प्रत्ययस्य उपस्थितौ कुत्रचित् दीर्घः भवति। अमराः विद्यन्ते अस्याम् इत्यत्र वतुप् इति आदेशः, मतुप् इत्यस्य वतुप् इति परिवर्तनं भवति। अमर इत्यस्य दीर्घादेशे कृते अमरावती, इन्द्रस्य नगरी अमरावती, तत्र दीर्घः भवति। पुनरेकवारं मतौ बहुवचो न जरादीनाम् इति दीर्घः, संज्ञायाम् इति सूत्रेण मकारस्य वकारादेशः, इदं किमपि नापेक्षते, केवलं मतौ बहुवचो न जिरादीनाम् इति दीर्घः भवति इति ज्ञेयम्। शराः सन्ति अस्यामिति, शरावती, तत्रापि शर प्लस वति दीर्घः भवति, शरावती। तत्र अग्रिमं सूत्रं शरादीनां च इति अस्ति, सो शरादीनां च इति सूत्रम्। पूर्वमस्माभिः मतौ इति सूत्रं दृष्टं, मतौ बहुवचो न जिरादीनाम्, इदानीं शरादीनां च। अनेन प्रकारेण एतानि त्रीणि सूत्राणि तथा च अग्रे विद्यमानानि त्रीणि सूत्राणि, एतेषाम् आनुपूर्वी इत्युक्ते सूत्रं तथा च एकमेकम् उदाहरणम् अत्र अस्माकम् अध्ययनार्थं वर्तते। अन्यदपि शब्दद्वयम् अस्ति, कालिदासः इति शब्दः। काली इति दीर्घः अस्ति, तत्र ह्रस्वः भवति, सो रिवर्स् विधि। काल्याः दासः कालिदासः, तत्र ज्ञापो संज्ञा संज्ञा छन्दसोर्बहुलम् इति ह्रस्वः भवति। शूर्पणखा इति अस्ति, अत्र शूर्पाणि इव कररुहाः अस्याः सा, नो चेत् शूर्पाणि इव नखाः अस्याः सा इति अत्र समासः सिद्ध्यति। सो दिस् इस् अ वेरी इंपॉर्टेंट विग्रह, शूर्पाणि इव कररुहाः, शूर्पाणि इव नखाः, शूर्पणखा इति अत्र शब्दः सिद्ध्यति। अत्र णत्वम् अस्माभिः पूर्वमपि दृष्टं, पूर्वपदात् संज्ञायाम् अगः इत्यनेन णत्वं भवति इति अत्र पूर्वं दृष्टं। तदनन्तरं शूर्पणखा इत्यत्र स्त्री प्रत्ययः कथं भवति इति चेत् स्वाङ्गाच्चोपसर्जनात् असंयोगोपधात् इति सूत्रेण विकल्पेन ङीष् प्रत्यये प्राप्ते नखमुखात् संज्ञायाम् इति सूत्रेण सः निषिध्यते। अत्र अस्ति किल स्वाङ्ग, सो स्वाङ्गम् अस्ति चेत् तत्र ङीष् भवेत् इति सामान्यः नियमः। तत्र नख इति शब्दः अस्ति चेत्
ङीष् न भवति इति निषेधः, अतः अजाद्यतष्टाप् इति टाप् इति प्रत्ययः भवति, अतः शूर्पणखा इति शब्दः सिद्ध्यति। अनेन प्रकारेण अत्र अस्मिन् लेखे केचन शब्दाः निर्दिष्टाः सन्ति। एतेषां विषये विग्रहवाक्यं किम्, समास प्रक्रियायां कुत्र दीर्घः भवति नो चेत् ह्रस्वः भवति, शूर्पणखा इत्यस्य विषयणत्वं कथं भवति, नो चेत् कः स्त्री प्रत्ययः प्रयुज्यते, तथा च किं सूत्रम् इति सर्वम् अध्ययनार्थम् अस्ति। सूत्रस्य व्याख्यानं तत्र नापेक्षते। इट मे कम एज अ मैच द पेयर और राइट द सूत्रम और दिस सूत्रम गिव्स विच प्रयोगा, एतादृशाः प्रश्नाः तत्र परीक्षायाम् अस्मिन् सन्दर्भे भवितुम् अर्हन्ति। अनेन प्रकारेण अत्र युष्माकं पुस्तके विद्यमानस्य 3अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। किञ्च अत्र समासप्रकरणम् इति चतुर्थस्य प्रकरणस्य अपि अध्ययनं सम्पूर्णरूपेण समाप्तम्। So there is a question over here. Can you explain this nityam part once again? So tatra nityam niraparadhah saha niraparadhi iti atra vigrahah diyate. So the point over here is this, that if you want to derive the word niraparadhi, it will require two steps. One will be the samasa step, the second will be the tadhita step. Instead of doing that, you just take one step of bahuvrihi samasa and derive the word niraparadhah. So nirgatah aparadhah yasmat saha, somebody who was summoned but then or somebody who was accused but then that person was found to be innocent, tadrisham asti chet niraparadhah ityeva shabdah vaktavyaha. परंतु नित्यम इति कश्चन अधिकः अर्थः तत्र विद्यते। नित्यम निरपराधः, अगेन एंड अगेन ही गेट्स अक्यूज्ड बट अगेन एंड अगेन ही इज फाउंड टू बी इनोसेंट और समथिंग, तादृशः अर्थः तत्र बहुव्रीहि समासेन सरलरूपेण न सिद्ध्यति। अतः तदर्थं सोपानद्वयस्य आश्रयं स्वीकर्तुं शक्यते इति अत्र आशयः। अत्र कश्चन प्रश्नः अस्ति, कुत्सितः अक्षः इत्यस्मिन् अर्थे नित्यम् एव काक्षः इति शब्दः सिद्ध्यति वा? आम्, तत्र कापथ्यक्षयोः इति सूत्रम्, अस्मिन् सूत्रे विकल्पः नास्ति। पथिन् तथा अक्ष इत्येतयोः उत्तरपदयोः का इति आदेशः भवति, काक्षः कापथः इति एव रूपम्। अत्र अन्ते शूर्पणखा शब्दस्य विषये पुनरेकवारं स्पष्टीकरोतु इति कश्चन प्रश्नः अस्ति। अवश्यं। तत्र किमस्ति, शूर्पणखा इत्यत्र बहूनि सोपानानि सन्ति। सर्वप्रथमं तु शूर्पाणि इव कररुहाः यस्याः सा इति प्रथमं सोपानम्, अत्र समासः भवति। अस्वपदविग्रहः, अतः नित्यसमासः अस्ति। तत्र प्रक्रियायां णत्वं भवति, तस्य सूत्रम् अत्र निर्दिष्टम्। इदानीं स्त्रीत्वे विवक्षिते, शूर्पणखा वाज अ लेडी, सो तत्र स्त्री प्रत्ययः भवेत्। कः स्त्री प्रत्ययः भवेत् इति चेत् तत्र बहवः स्त्री प्रत्ययाः सन्ति। ङीप् अस्ति, ङीष् अस्ति, ङीन् अस्ति, टाप् डाप् चाप्, बहवः स्त्री प्रत्ययाः सन्ति अष्टाध्याय्यां। तत्र स्वाङ्गाच्चोपसर्जनात् असंयोगोपधात् इति किञ्चित् सूत्रं, पुनरेकवारं व्याख्यानम् अपेक्षते। अनेन सूत्रेण अत्र ङीष् इति प्रत्ययः प्राप्नोति। किमर्थं प्राप्नोति, अस्मिन् सूत्रे स्वांग इति अस्ति, सो दैट इज द रेफरेंस। यू आर टॉकिंग अबाउट नख व्हिच इज द पार्ट ऑफ योर बॉडी, सो स्वांग इति अत्र निर्देशः अस्ति। अतः अत्र अनेन सूत्रेण ङीष् इति प्रत्ययः प्राप्नोति। परन्तु तदनन्तरं तस्य निषेधः अपि कृतः अस्ति। नखमुखात् संज्ञायां न, न इति अनुवृत्तिरूपेण आगच्छति। नखमुखात् संज्ञायां, इफ दैट स्वांग इज अ नख और मुख, then you do not get a niche. सो तत्र ङीष् इति निषिध्यते। अतः कः प्रत्ययः, तर्हि अकारान्तम् अङ्गम् अस्ति, अतः अजाद्य तष्टाप् इति टाप् प्रत्ययः। So to be honest, all this you will appreciate properly if you have studied these sutras along with their vyakhya. But we don't have time, or this is not required right now. इदानीं केवलं केन सूत्रेण किं भवति किं न भवति इति लघुरूपेण ज्ञातव्यं। तदेव अत्र अस्ति। स्वाङ्गाच्चोपसर्जनात् इति सूत्रेण ङीष् प्रत्यये प्राप्ते नखमुखात् संज्ञायाम् इति निषिध्यते, अतः अजाद्यतष्टाप् इति टाप् प्रत्ययः भवति इति अत्र उत्तरम्।